व्यापारं चतुराननैकविकृतं व्याकुर्वती कुर्वती रुद्राक्षग्रहणं करेण सततं बाहूर्मिखं नोलिता उत्फुल्लं दमलारविन्दं अदरीकृत्य स्फुरन्ति सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहास प्रभा कर्पूरद्युतितस्करेण महसा कल्माशयन्त्याननं श्रीकामाक्षि शिवप्रिये पतिरिव श्रीमन्दहासोऽपिते आलिङ्गत्यतिपीवरासनतटे बिम्बागरं चुम्बति प्रौढं रागवरम्यनत्ति मनसो धैर्यं धुनीतेतरा वैचत्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षि स्मितकन्दलैस्तव तुलामारोढुमुद्योगिनी ज्योत्स्नासंजलराशि पोषणतया तुष्यां प्रपन्ना दशा लावण्याम्बुदिनी मृणालवलयैर्शृङ्गारगञ्जद्विप ग्रामण्यश्रुतिचामरैस्तरुणिम स्वराज्यबीजाङ्कुरैः आनन्दामृतसिन्धुवीचिपृषदैः हास्याज्जगंसैस्तव श्रीकामाक्षि मतानमन्दहसितये मत्कं मनःकल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यारच्छटा सञ्चोणिमपुञ्जमद्यसरणिम् मातः परिष्कुर्वती या वैदज्ञमुपैति शङ्करजटा कान्तारवाटीपद सर्वापि पयसद स्मितद्युतिरसौ कामाक्षि ते मञ्जुना सन्नामैकजुषा जनेन सुलभम् संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरोरुत्पत्स्यमानम् फलम् प्रातं येन विकस्वरा कुसुमवत् प्रागल्प्यमभ्येयुषि कामाक्षि स्मितचातुरी तव मम क्षेमं करी कल्पता दानुष्काग्रसरस्य लोल कुटिल ब्रूलेकया बिभ्रतो नीलालोकशिलीमुखं नववय साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननिते कामाक्षि हासाङ्कुरः वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियम् यन्नाकम्पतकालकूटकबलीकारे सुचुम्बेन यत् ग्लान्या सक्षुषिरोषितानलसिके रुद्रस्य तत्तादृशम् चेतो यत्प्रसवम् स्मरज्वलसिके ज्वालेन मेलिष्यते तत्कामाक्षि तव स्मितांशुकणिका हेलाभवम् प्राभवम् सम्पिन्नेव सुपर्वलोकतटिनी वीचेचयामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरि नीले महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचि कालाञ्जनस्पर्धिना
कालिम नाकच रोचिषा व्यति करे कांची दशाम श्रुति जानी मो जगदीश्वर प्रणयिनी त्वन्मन्दहास प्रभा श्री कामाक्षि सरोजिनी अभिनवा ईशायत सर्वधा हास्येन्तोरवलोकने पशुपतेः अभ्येति संफुल्लता तन्द्रालुक्तत भाव एव तनुते तत्त्वै परित्यक्रमम् यान्ति लोकिति मानमभ्यतटिनी दातुच्छटाकधमैः भान्ति बालगगस्ति मालिकिरणैः मेघावली शारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानीनते कामाक्षि स्मितरोचिषा समदशा आरोढुमाकाङ्क्षति श्रीकामाक्षि मुकेन्दुभूषणमिदं मन्दस्मितं तावकम् नेत्रानन्दकरं तथा किमकरो गच्छेद्यता तिग्मता शीतं देवी तथा यथा हिमजलं सन्तापमुद्रास्पदम् श्वेतं किञ्च तदा यदा मलिनतां दत्ते च मुक्ता मणिः सम्मन्दस्मितमञ्जरि प्रसुमरां कामाक्षि चन्द्रातपम् सन्तसन्तत आमनन्त्यमलता तल्लक्षणं लक्ष्यति यन्नासौ विदुनोति तापमधिकम् नाभ्यन्तरं मानसम् द्वान्तं तत्कलु दुःखिनो वयममी केति जानीमहि नम्रस्य प्रणय प्ररोहकलद छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षिरागेण ते बन्दूकप्रसव श्रियुञ्जितवतो बङ्गीयसीं तादृशी बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्नावयस्यायति मुक्तानां परिमोचनं विदधत तत्प्रीति निष्पादिनी भूयो दूरत एव धृतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी कामाक्षि स्मितमञ्जरि तव कथं कम्बोद्धुनामश्नुति श्रीकामाक्षि तव स्मितद्युतिझरि वैदध्यलीलायितम् पश्यन्नोऽपि निरन्तरं सुविमलं मान्या जगन् मण्डले लोकं वासयितुं किमर्थमनिशं प्राकाश्यमातन्वती मन्दाक्षं विरणीयवस्तु विभवो मन्दारचन्द्रादयः क्षीराब्धिरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षि वलक्षिमोचयन्ति देवि किञ्चिद्विदं ब्रूमहि एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि दधाद्यसौ तु सततं लक्ष्मीं च वागीश्वरी
श्रीकाञ्चीपुररत्नदीपकनिके तान्येव विश्वान्तरे चाकोराणि चराचरेश्वरि परम् धन्यानि मन्यामहे कम्पातीर कुटुम्बसङ्क्रमकला चुञ्चूनि कामाक्षिते नित्यं यानि मृदस्मितेन्दु महसा आस्वादमातन्वति शैत्य प्रक्रममाश्रितोऽपि नमता जाड्य प्रथां दूनयन् राघव्यञ्जनपेशलोऽपि निरिजे वैमल्यमुल्लासयन् लीलालापपुरःसरोऽपि सततम् वाचम्यमान् प्रीणयन् कामाक्षि स्मितरोचिषा तव समुल्लासकृतम् मन्यते श्रोणी चञ्चलमेकलामुकरितम् लीलारतम् मन्तरम् ब्रुवल्ली चलनम् कटाक्षवलनम् मन्दाक्षवीक्षासनम् यद्वैदध्यमुखेन मन्मदरिपुम् सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततम् तस्मै नमस्कुर्महि श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतस्वेतिम सार्वभौमशरणि प्रागल्भ्यमव्येयुषि चन्द्रोऽयं युवराजतां कलयति चेटी दुरं चन्द्रिका गङ्गा सा च सुधाजरि सहचरि सागर्म्यम् आलम्बति ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्य प्रशान्तिं विना त्वं मन्दस्मितरोचिषा तनुमताम् कामाक्षि रोचिष्णुना सन्तापोऽपि निवार्यते मम च प्राचुर्यं कुर्यति सौन्दर्यं परिपूर्यति जगति सा कीर्तिं च सञ्चायति वैमल्यं कुमुदश्रियाङ्गिमरुच कान्त्यैव सन्दूष्यति ज्योत्स्नारोचि अपि प्रदोष समयम् प्राप्यैव सम्पद्यते स्वच्छत्वं नवमुक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्यास्मितदीविते विशदि मा नैसर्गिको सति प्राकाश्यं परमेश्वर प्रणयिनि त्वं मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीम् अक्षयाम् यद्भीत्येव निलीयते मकरो मेघोदरी सुप्तिका गर्भे मौक्तिका मण्डली च सरसम् मध्ये मृणाली च सम् केरम्बे च गुहे च हर्षभरितम् वात्सल्यमं पूरय मारद्रोहिणि पूरुषे सह भुवम् प्रेमाकुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदध्यमुत्तालयत् कामाक्षि स्मितमञ्जुषा तव कथं कारं मया कथ्यते सम्प्रद्द्विजराजकोप्यविरतम् कुर्वन् द्विजै सङ्गमम् वाणी बद्धति दूरगोपि सततम् तत्सागचर्यं वहन्
ऐश्रान्तं पशु दुर्लभोऽपि कलयन् पत्यमुपसूनां रतिं श्रीकामाक्षि समस्मितामृतरस स्यन्धोमयि स्यन्दथम् श्रीकामाक्षि महेश्वरि निरुपम प्रेमाङ्कुर प्रक्रमम् नित्यं यत्प्रकटीकरोति सहजम् उन्निद्रयं माधुरी तत्तादृतव मन्दकाससुषम मातः कथं मानिता तमूर्ध्नासुर निम्नगाञ्चकैकाम् इन्दोश्च तं निन्दति ये माधुर्यविहारमन्तपभुवो ये चैत्यमुद्राकराः ये वै शर्यदशाभिशेष शुभकास्ते मन्द हासाङ्कुराः कामाख्या सहजम् गुणत्रयमिदम् पर्यायतः कुर्वतान् वाणी गुम्भरडम्बरे च हृदये कीर्ति प्ररोये च मे कामाख्या मृदुलस्मितां सुनिकरा दाक्षान्तके वीक्षणे मन्दाक्षग्रहिलाहिम द्युतिमयूक आक्षेप दीक्षाकुराः दाक्ष्यं पक्ष्मलयन्तु मार्चिक गुडद्राक्षाभवं वक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयु मनः जात्याशीतलशीतलानि मथुरा एतानि भूतानि ते गाङ्गानीव पयांसि देवि पटलान् यल्पस्मितज्योतिषाम् येन पङ्कपरम्परामिलिता एकाम्रनाथ प्रिये श्रीकामाक्षि परं मदीयदिशना प्रक्षालयन्तु क्षणम् श्रान्तं परतन्त्रितः पशुपति स्वन्मन्दहासाकुरैः श्रीकामाक्षितधीयवर्ण समत सङ्गेन शङ्कामहे इन्दुं नाकदुनीं च शेखरयते मालां च दत्ते न वैः वैकुण्ठैरवकुण्ठनं च कुरुते दूलीचयैर्भास्मनैः श्रीकामाक्षि भव प्रिये मृदुम च सौरभ्यमुद्रास्पदम् प्रौढप्रेमलता नवीन कुसुमम् मन्दस्मितं तावकम् मन्दं कन्दरति प्रियस्य वदनालोके समभाषणे स्नक्ष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे कुल्लति किं त्रयि श्रोतसमम्बिके परिणतं श्रोतश्चतुर्थं नवम् पीयूषस्य समस्ततापहरणम् किं वा द्वितीयं वपुः किं स्विन्नैकटिकं गिरो मधुरिम हव्यासायनव्यं पयः कामाक्षि स्मर शासन प्रियतमे मन्दस्मितं तावकम् भूषावक्त्र सरोरुहस्य सहजा वाचां सखी शाश्वती नीमि ब्रह्म सन्तते पशुपतेः सौभीदृशां पारणा जीवातुर्मदन श्रियत् शशिरुचे उच्चाटनी देवता श्रीकामाक्षि गिरा अभूमिमयति
आस प्रभा मंजरी सुहृति श्वेति मकंदलस्य वसति श्रृंगार सार श्रियः पूर्ति सुक्ति जरी रसस्य लहरि कारुण्य पातो निदेहे वाटी काचन कौसुमी मधुरिम स्वाराध्य लक्ष्म्यास्तव श्रीकामाख्य ममास्तु मंगलकरी हास प्रभा चातुरी जन्तूनां जनि दुःख मृत्युलहरि संतापनं कुंततः प्रौढानुग्रह पूर्ण शीतल रुच नित्योदयं बिभ्रतः श्रीकामाक्षि विश्रुत्वराइव करा हासाङ्कुरास्ते कटात् आलोकेन निधन्युरन्ततमस सोमस्य मे संततिम् उत्तुङ्गस्तनमण्डलस्य निलस लावण्यलीलानटि रङ्गस्य स्फुटमूर्ध्व सीमनिमुः प्राकाश्यमभ्येयुषि श्रीकामाक्षितमस्मित द्युतिगते बिम्बोष्टकान्त्यम् कुरैः चित्रं वेद्रमुद्रिकां वितनुते मूर्तिं वितानश्रियम् स्वाभाव्यात्तव वक्त्रमेव ललितम् सन्तोषसम्पादनम् शम्भो किं पुनरञ्चितस्मितरुच पाण्डित्यपात्रीकृतम् अम्बोजं स्तवयेव सर्वजगताम् सख्युप्रियम् बाहुकम् कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विदम् राजति पुम्भिन्निर्मलमानसेर्विदधति मैत्रीरसम् निर्मलम् कर्तुम् कर्मलयम् च निर्मलतमाम् कीर्तिम् लभन्ते तदा सूक्तिम् पक्ष्मलयन्ति निर्मलगुणाः यत्तावका सेवकाः तत्कामाक्षिस्तवस्मितस्य कलया नैर्मल्यसीमानि देहि आकर्षन्नयनानि नाति सदसाम् शैत्येन संसम्भयन् इन्दुम् किञ्च विमोहयन् पशुपतिम् विश्वार्तिमुच्चाटयन् हिंसन् संस्मृतिदम्बरम् तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदार्ति तापतमसो विद्वेषणे चेतताम् क्षेपीयः क्षपयन्तु कल्मषभयानि अस्माकमल्पस्मित ज्योतिर्मण्डल सम्प्रमास्तव शिवे कामाक्षि रोचिष्णवः पीडा कर्मट कर्म धर्म समय व्यापार तापानल श्रीपाता नव वर्ष वर्षण सुदा श्रोतस्विनी श्रीकराः श्रीकामाक्षि तव स्मितैन्दवमः पूरे परिस्पूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभम् दौर्गत्य प्रसरातमः पटलिका सागर्म्यनाभिभ्रति किं किं कैरव सागचर्य पदवी प्रीत्यां न दत्ते पदम् मन्दारादिषु मन्मतारिमहिषि प्राकाश्य रीतिं निजाम् कादाचिक्कतया विशङ्क्य बहुषु वैषद्यमुद्रा गुणः सातत्येन तव स्मिते वितनुते
इन्द्राणि भवीति होत्रनि वगे कर्मौघछन्दानि प्रौढिम्ना बहुलीकृते निपतितम् सन्तापचिन्ता कुलम् मातर्मां परिकिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिगणैः शैशीर्यक्रीडाकरैः भाषाया रसनाग्रकेन जुष शृङ्गारमुद्रा सखि लीला जातरति सुखेन नियम स्नाय मेनात्मजे श्रीकामाक्षि सुधामयी वशिशिरा श्रोतस्विनी तावकी गाढानन्द तरङ्गिता विजयते हास प्रभा चातुरी सन्तापम् विरणीकरोतु सकलम् कामाक्षि वच्चेतना मर्जन्ती मधुरस्मितामरधुनि कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मतमरु लोलेषु येषु स्फुटम् प्रेमेन्दु प्रतिबिम्बितो वितनुते कौतूहलम् सूचते चेतक्षीरपयोधिमन्दनचल रागाख्यमन्दाचल क्षोभव्यावृतिसम्भव जननिते मन्द स्मितश्रीसुदाम् स्वादम् स्वादमुदीत कौतुकरसम् नेत्रत्रयी शाङ्करी श्रीकामाक्षीरन्तरम् परिणमति आनन्द वीचीमयी आलोके तव पञ्चसायकरिपोः उद्धामकौतूहल प्रेङ्कन् मारुत घट्टन प्रचलितात् आनन्द दुग्धाम्बुदेहे काचिद्वीचिरुदञ्चति प्रतिनवा संविप्ररोगात्मिका कामाक्षि कविश्वरास्मितमिति व्याकुर्वते सर्वदा सोक्तिशीलयते किमद्रितनये मन्दस्मितार्थे मुहुः माधुर्यागमसम्प्रदायमतवा सोक्तिस्तु मन्दस्मितम् इत्थम् कामपि गाहते मम मन सन्देहमार्दभ्रमी श्रीकामाक्षिण पारमार्त्यसरणि स्फूर्तौ निधत्ते पदम् क्रीडालोलकृपा सरोरुहमुखि सौदाङ्गणेभ्यः कवि श्रेणी वाक् परिपाटिकामृतजरि सूती गृहेभ्यः शिवे निर्वाणाङ्कुर सार्वभौम पदवी सिंहासनेभ्यः स्तव श्रीकामाक्षि मनोज्ञमन्दरसित ज्योतिष्कणेभ्यो नमः आयामेव निभावयन् मनसि पादारविन्दम् पुरः पश्यन् नारपते स्तुतिम् संयतम् लब्ध्वा कटाक्षच्छविम् कामाख्या मृदुलस्मिताम् सुलहरि ज्योत्सालयस्यान्विता आरोहत्यपवर्गसौदवलभी आनन्द वीक्षीमयी इति श्रीमुख पञ्चशतिस्तोत्रम् सम्पूर्णम्।